श्रीमद् रामायणे आदिकाव्ये किष्किन्धाकाण्डे षष्टितमः सर्गः। ततः कृतोदकं स्नातं तं गृध्रं हरियूथपाः उपविष्टा गिरौ रम्ये परिवार्य समन्ततः। तमङ्गदमुपासीनं तैः सर्वैः हरिभिर्वृतं जनितप्रत्ययो हर्षात् सम्पातिः पुनरब्रवीत्। कृत्वा निशब्दमेकाग्राः शृण्वन्तु हरयो मम तथ्यं संकीर्तयिष्यामि यथा जानामि मैथिलीम्। अस्य विन्ध्यस्य शिखरे पतितोऽस्मि पुरानघः सूर्यतापपरीताङ्गः निर्दग्धः सूर्यरश्मिभिः। लब्धसंज्ञस्तु षड्रात्रात् विवशो विह्वलन्निव वीक्षमाणो दिशः सर्वाः नाभिजानामि किञ्चन। ततस्तु सागरान् शैलान् नदीः सर्वाः सरांसि च वनानि च प्रदेशांश्च निरीक्ष्य मतिरागता। हृष्टपक्षिगणाकीर्णः कन्दरोदरकूटवान् दक्षिणस्योदधेस्तीरे विन्ध्योऽयमिति निश्चितः। आसीच्चात्राश्रमं पुण्यं सुरैरपि सुपूजितं ऋषिः निशाकरो नाम यस्मिन् उग्रतपाभवत्। 8 वर्षसहस्राणि तेनास्मिन् ऋषिणा विना वसतो मम धर्मग्ने स्वर्गते तु निशाकरे। अवतीर्य च विन्ध्याग्रात् कृच्छ्रेण विषमाच्छनैः तीक्ष्णदर्भां वसुमतीं दुःखेन पुनरागतः। तं ऋषिं द्रष्टुकामोऽस्मि दुःखेनाभ्यागतो भृशम् जटायुषा मया चैव बहुशोऽधिगतो हि सः। तस्याश्रमपदाभ्यासे वपुर्वाताः सुगन्धिनः वृक्षो नापुष्पितः कश्चित् अफलो वा न दृश्यते। उपेत्य चाश्रमं पुण्यं वृक्षमूलमुपाश्रितः द्रष्टुकामः प्रतीक्षे च भगवन्तं निशाकरम्। अथ पश्यामि दूरस्थं ऋषिं ज्वलिततेजसं कृताभिषेकं दुर्धर्षम् उपावृत्तमुदङ्मुखम्। तं वृक्षाः सृमराः व्याघ्राः सिंहा नानासरीसृपाः परिवार्योपगच्छन्ति धातारं प्राणिनो यथा। ततः प्राप्तं ऋषिं ज्ञात्वा तानि सत्त्वानि वै ययुः प्रविष्टे राजन् यथा सर्वं सामात्यकं बलम्। ऋषिस्तु दृष्ट्वा मां तुष्टः प्रविष्टश्चाश्रमं पुनः मुहूर्तमात्रान् निर्गम्य ततः कार्यमपृच्छत।
सौम्य वैकल्यतां दृष्ट्वा रोम्णां तेनावगम्यते अग्निदग्धा विमौ पक्षौ प्राणाश्चापि शरीरके गृध्रौ द्वौ दृष्टपूर्वौ मे मातरिश्वसमौजवे गृध्राणां चैव राजानौ भ्रातरौ कामरूपिणौ ज्येष्ठो हि त्वं तु सम्पाते जटायुरनुजस्तव मानुषं रूपमास्थाय गृह्णीतां चरणौ मम किं ते व्याधिसमुत्थानं पक्षयोः पतनं कथं दण्डो वायं धृतः केन सर्वमाख्याहि पृच्छतः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 6तमः सर्गः।